द्वात्रिंशद्वर्णमन्त्रोऽयं शङ्करप्रतिभाषितः। अन्नपूर्णा महाविद्या सर्वमन्त्रोत्तमोत्तमा। पूर्वमुत्तरमुच्चार्य सम्पुटीकरणमुत्तमम्। स्तोत्रमन्त्रस्य ऋषिर्ब्रह्मा छन्दोत्रिष्टुबुधाहृतः। देवता अन्नपूर्णा च ह्रीं बीजमम्बिका स्मृता। स्वाहा शक्तिरिति ज्ञेयं भगवति कीलकं मतम्। धर्मार्थकाममोक्षेषु विनियोग उदाहृतः। ॐ ह्रीं भगवति माहेश्वरी अन्नपूर्णायै स्वाहा। सप्तार्णवमनुष्याणां जपमन्त्रः समाहितः। अन्नपूर्णे इमं मन्त्रं मनुसप्तदशाक्षरं। सर्वसम्पत्प्रदो नित्यं सर्वविश्वकरी तथा। भुवनेश्वरीति विख्याता सर्वाभीष्टं प्रयच्छति। हृल्लेखेयमिति ज्ञेयम् ओङ्काराक्षररूपिणी। कान्तिपुष्टिधनारोग्य यशांसि लभते श्रियम्। अस्मिन् मन्त्रे रतो नित्यं वशयेत् अखिलं जगत्। अङ्गन्यासः ॐ अस्य श्री अन्नपूर्णामाला मन्त्रस्य ब्रह्मार्षये नमः शिरसि। ॐ अन्नपूर्णा देवतायै नमः हृदये। ॐ ह्रीं बीजाय नमः नाभौ। ॐ स्वाहा शक्तये नमः पादयो। ॐ धर्मार्थकाममोक्षेषु विनियोगाय नमः सर्वाङ्गे। करन्यासः ॐ ह्रां अङ्गुष्ठाभ्यां नमः। ॐ ह्रीं तर्जनीभ्यां नमः। ॐ ह्रूं मध्यमाभ्यां नमः। ॐ ह्रैं अनामिकाभ्यां नमः। ॐ ह्रीं कनिष्ठिकाभ्यां नमः। ॐ ह्रः करतलकरपृष्ठाभ्यां नमः। हृदयादिन्यासः ॐ ह्रां हृदयाय नमः। ॐ ह्रीं शिरसि स्वाहा। ॐ इह शिखायै वषट्। ॐ ह्रैं कवचाय हुम्। ॐ ह्रौं नेत्रत्रयाय वौषट्। ॐ ह्रः अस्त्राय फट्। ध्यानम् रक्तां विचित्रवसनां नवचन्द्रचूडां। अन्नप्रदाननिरतां स्तनभारनम्रां। नृत्यन्तमिन्दुसकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीं। मालामत्रः ॐ ऐं ह्रीं श्रीं क्लीं नमो भगवति माहेश्वरी अन्नपूर्णे। ममाभिलषितमन्नं देहि स्वाहा। ॐ ऐं ह्रीं श्रीं क्लीं मन्दारकल्पहरिचन्दनपारिजातमध्ये शशाङ्कमणिमण्डितवेदिसंस्थे।
अर्धेन्दुमौलि सुललाटषडर्धनेत्रे भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम्। क्लीं श्रीं ह्रीं ऐं ॐ। ॐ ऐं ह्रीं श्रीं क्लीं केयूरहारकनकाङ्गदकर्णपूरे काञ्चीकलापमणिकान्तिलसद्दुकूले दुग्धान्नपात्रवरकाञ्चनदर्विहस्ते भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम्। ॐ क्लीं श्रीं ह्रीं ऐं ॐ। ॐ ऐं ह्रीं श्रीं क्लीं आलीकदम्बपरिसेवितपार्श्वभागे शक्रादिभिर्मुकुलिताञ्जलिभिः पुरस्तात् देवी त्वदीयचरणौ शरणं प्रपद्ये भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम्। ॐ क्लीं श्रीं ह्रीं ऐं ॐ। ॐ ऐं ह्रीं श्रीं क्लीं गन्धर्वदेवर्षि नारद कौशिकात्रिव्यासाम्बरीशकलशोद्भव कश्यपाद्याः भक्त्या स्तुवन्ति निगमागमसूक्त मन्त्रैर्भिक्षा प्रदेहि गिरिजे क्षुधिताय मह्यम्। क्लीं ॐ श्रीं ह्रीं ऐं ॐ। ॐ ऐं ह्रीं श्रीं क्लीं लीलावचांसि तव देवि ऋगादिवेदाः सृष्ट्यादिकर्मरचना भवदीयचेष्टा त्वत्तेजसा जगदिदं प्रतिभाति नित्यं भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम्। क्लीं श्रीं ह्रीं ऐं ॐ। ॐ ऐं ह्रीं श्रीं क्लीं शब्दात्मिके शशिकलाभरणार्धदेहे शम्भोरुरस्थल निकेतन नित्यवासे दारिद्र्यदुःखभयहारिणिका त्वदन्या भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम्। क्लीं श्रीं ऐं ॐ। ॐ ऐं ह्रीं श्रीं क्लीं सन्ध्यात्रये सकलभूसुरसेव्यमाने स्वाहा स्वधासि पितृदेवगणार्तिहन्त्री जायासुता परिजनातिथयोन्नकामा भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम्। क्लीं श्रीं ह्रीं ऐं ॐ। ॐ ऐं ह्रीं श्रीं क्लीं
सद्भक्तकल्पलतिके भुवनं कवन्द्ये भूतेशहृत्कमलमग्न कुचाग्रभृङ्गे कारुण्यपूर्णनयने किमुपेक्षसे मां भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम् क्लीं श्रीं ह्रीं ऐं ॐ ऐं ह्रीं श्रीं क्लीं अम्बत्वदीयचरणाम्बुजसंश्रयेण ब्रह्मादयोऽप्यविकला श्रियमाश्रयन्ते तस्मादहं तव नतोऽस्मि पदारविन्दे भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम् क्लीं श्रीं ह्रीं ऐं ॐ ऐं ह्रीं श्रीं क्लीं एकाग्रमूलनिलयस्य महेश्वरस्य प्राणेश्वरी प्रणतभक्तजनाय शीघ्रं कामाक्षी रक्षितजगत्त्रितयेन्नपूर्णे भिक्षां प्रदेहि गिरिजे क्षुधिताय मह्यम् क्लीं श्रीं ह्रीं ऐं ॐ ऐं ह्रीं श्रीं क्लीं भक्त्या पठन्ति गिरिजादशकं प्रभाते मोक्षार्थिनो बहुजना प्रथितान्नकाम प्रीता महेशवनिता हिमशैलकन्या तेषां ददाति सुतरा मनसेप्सितानि क्लीं श्रीं